बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते पंचम स्कंधे अथ नवमो अध्यायः। श्रीशुक उवाच। अथ कस्यचिद् विजवरस्याङ्गिरः प्रवरस्य शमदं तपः स्वाध्याय अध्ययन त्याग संतोष तितिक्षा प्रश्रय विद्यानसूयात्मज्ञान ज्ञानानंदय उक्तस्यात्म सदृश श्रुत शीलाचार रूपौदार्य गुणा नवसौदर्याम् अंगजा बभूवुर्मितार्याम्यस्तु तत्र पुंस्तं परं भागवतं राजर्षि प्रवरं भारतम् उत्सृष्ट मृगशरीरं चरम शरीरेण विप्रत्वं गतमाहुः। तत्रापि स्वजनसंगाश्च भ्रशमुद्विजमानो भगवतः कर्मबन्धध्वंसन श्रवण स्मरण गुणविवरण चरणारविन्दयुगलं मनसा विदधात्मनः प्रतिघातमाशङ्कमानो भगवदनुग्रहेण अनुस्मृत स्वपूर्वजन्म अवलिरात्म आत्म उन्मत्त जड़ान्ध स्वरूपेण लोकस्य तस्यापि हा वा आत्मजस्य विप्रः पुत्र स्नेहानुबद्धमना असमावर्तनात् संस्कारान् यथोपदेशं विदधान उपनीतस्य च पुनः शौचाचमनादीन् कर्मनियमान् अभिप्रेतानपि समशिक्षयन् अनुशिष्टेन हि भाव्यं पितुः पुत्रेणेति स चापि तदुहा पितृसन्निधावे वासधृचीनमिव स्म करोति छन्दांस्य अध्यापयिष्यन् सह व्याहृतिभिः सप्रणवशिरस्त्रिपदीं सावित्रीं ग्रीष्मवासन्तिकान्मासान् धियानम् अप्यसंवेतरूपं ग्राहयामास। एवं स्वतनुज आत्मन्युरागवेशचित्तः शौचाध्ययनव्रतनियम अकुर्वन् लशुश्रूणाद्यौ कुर्वाणक कर्माण्यनभियुक्तान्यपि समुनुष्टेन भाव्यमित्यसदाग्रहः पुत्रम् अनुशास्य स्वयं तावद् अनिगतमनोरथः कालेनाप्रमत्तेन स्वयं गृह एव प्रमत्त उपसंहृतः। अथ यवीयसी द्विजसती स्वगर्भजातं मिथुनं सपत्न्या उपन्यस्य स्वयमनुसंस्थया पतिलोकं गात्। पितर्युपरते भ्रातर एनमत्तत्प्रभावविदस्त्रय्यां विद्यायामेव पर्यवसत मतयो न परविद्यायां जडमतिरिति भ्रातुरनुशासननिर्बन्धान्यव्रतसन्त प्राकृतैर्द्विपदशुभिरुन्मत्तजडबधिर्मुखेत्यभिभाष्यमाणो यदा तदनुरूपाणि प्रभाषते कर्माणि च कार्यमाणः परेच्छया करोति विष्टितो वेतनतो वा याञ्छया यदृच्छया वोपसादितमल्पम् बहुमृष्टं कदन्नं वाभ्यपहरति परं नेन्द्रियप्रीतिनिमित्ते निवृत्तनिमित्त स्वसिद्ध विशुद्धानुभवानंद स्वात्मलाभ अधिगमः सुख दुःखयोर्द्वन्द्वनिमित्तयोर संभावित देहाभिमानः शीतोष्णवातवर्षेषु वृष इवानावृतांगः पीनः सहननांगः स्थण्डिल संवेशनानुमर्दनामज्जनरजसा महामणिरिवान अभिव्यक्त ब्रह्मवर्चसः कुपटावृत कटिरूपवती तेनु
रुंसिणा द्विजातिरिति ब्रह्मबन्धुरिति संज्ञया तज्जनावमतो विचचार। यदा तु परत आहारं कर्म वेतनत ईहमानः स्वभ्रातृभिरपि केदारकर्मणि निरूपितस्तदपि करोतु तो न समं विषमं न्यूनमधिकमिति वेद। कणपिन्या कफलीकरण कुलमास स्थालीपुरीषादीन्यप्य मृतबद्धभ्य बह। अथ कदाचित् कश्चिद् भद्रकाल्यै पुरुषपशुमालभतापत्यकामः तस्य हा देवमुक्तस्य पशोः पदवीं तदनुचराः परिधावन्तः निशीथसमये तमसावृतायाम् अधिगतपशव आकस्मिन् विधिना केदारान् वीरासनेन मृगवराहादिभ्यः संरक्षमाणं गिरः प्रवरश्रुतम् अपश्यन्। अथ ता एनमनवद्य क्षणम् अवमृश्य भरतकर्मनिष्पत्तिं मन्यमाना बद्ध्वा रसनया चण्डिकागृहम् उपनिन्युर्मुदा विकसितवदनाः। अथ पडयस्तं स्वविधिनाभिषिच्याह तेन वाससाच्छाद्य भूषणालेपस्रक्तिलकादि अभिरुपस्कृतं भुक्तवन्तं धूपदीपमाल्यलाजकिशलयाङ्कुरफलोपहारोपेतया वैशसंस्थया महता गीतस्तुतिमृदङ्गपणवघोषेण च पुरुषपशुं भद्रकाल्याः पुरत उपवेशयामाशुः। अथ वृषलराजपणिः पुरुषपशोरसृगाशवेन देवीं भद्रकालीं यक्ष्यमाणस्तदभिमन्त्रितशिमितिकरालनिशि तमुपादते। इति तेषां वृषलानां रजस्तमः प्रकृतीनां धनमदरजोषिक्तमनसां भगवत्कलावीरकुलं स्वैरं विहरतां हिंसाविहाराणां कर्मातिदारुणं यद् ब्रह्मभूतस्य साक्षात् ब्रह्मर्षिसुतस्य निर्वैरस्य सर्वभूतसुहृदः सूनायाप्यनुमतमालम्बनं तदुपलभ्य ब्रह्मतेजसा तिदुर्विषहेण दन्दह्यमानेन वपुषा सहसोच्चाट सैव भ्रशममर्ष रोषावेशरभस विलसित भ्रकुटि विटपकुटिलद्रष्टारुणेक्षणाटोपाति भयानकवदना हन्तु कामे वेदं महाट्टहासमतिसंरम्भेण विमुञ्चन्ति। तत उत्पत्य पापीयसां दुष्टानां तेनैवासिना विवृक्कशीर्णां गलात् स्रवन्तं सृगाशवम् अति उष्णं सहगणेन निपीयातिपानमदविह्वलोच्चैस्तरां स्वपार्षदैः सह जगौ ननन् शिरः कन्दुकलीलया। एवमेव खलु महदभिचारातिक्रमः कार्त्स्येनात्मने फलते। न वा एतद्विष्णुदत्तमहाद्भुतं यद् सम्भ्रमः स्वशिरच्छेदन आपतिते विमुक्तदेहाध्यात्मभावसुदृढहृदयग्रन्थीनां सर्वसत्त्वसुहृदात्मनां साक्षात् भगवता निमिषतैस्तैर्भावैः तत्पादमूलम् महापुराणे संहितायां पंचम स्कन्धे जड़ भरतचरिते नवमो अध्यायः। की जय। व्रजत इक्षुमति तत्कुलपतिना शिविकावाह पुरुषान्वेष
द्विजवर उपलब्ध एष पीवा युवा सन्नः खरबद्धुरम् प्रभ मतदर भावः। यदा हि द्विजवरस्येषु मात्रावलोकानुगतेन समाहिता पुरुषगतिस्तदा विषमगतां स्वशिविकां रहुगण उपधार्य पुरुषानधिवहत आह हे बोढारः साध्वतिक्रमत किमति विसम्मुह्यते यानमिति। अथता ईश्वरवचः सोपालम्भम् उपाकर्ण्योपाय तुरीयाङ्क्षिकी तमनशस्तं विज्ञापयाम न वयं नरदेव प्रमत्ता भवन्नियमानुपथाः साध्वेव वहामः अयम् अधुनैव नियुक्तोऽपि न द्रुतं व्रजति स्नानेन सह बोढुं हा वयं पारयाम इति। सांसर्गिको दोष एव नूनमेकस्यापि सर्वेषां सांसर्गिकाणां भवितुमर्हतीति निश्चित्य निशम्य कृपणवचो राजा रहुगण उपासितवृद्धोऽपि निसर्गेण बलात्कृत ईषदुत्थितमन्युर्विस्पष्ट ब्रह्मतेजसं जातवेदसमिव रजसावृतमतिराह। अहो कष्टं भारतक्यक्तमुरुपरिश्रान्तो दीर्घमध्वानमेक एव ऊहिवान् सुचिरं नातिपीवा न सङ्घन्नाङ्गो जरसा चोपद्रुतो भवान् सखे नो एवापर एते सङ्घट्टिन इति बहु विप्रलम्भोऽप्यविद्यया रचित द्रव्यगुणकर्माशय स्वचरेवरे वस्तूनि संस्थानविशेषेऽहं ममेत्यनध्यारोपितमिथ्याप्रत्ययो ब्रह्म शिव। अथ पुनः स्वशिविकायां विषमगतायां प्रकुपित उवाच रहुगणः किमिदमरे त्वं जीवन्मृतो मां कदर्थीकृत्य भर्तृशासनमतिचरसि प्रमत्तस्य च ते करोमि चिकित्सां दण्डपाणिरिव जनताया यथा प्रकृतिं स्वां भजिष्यसि इति। एवं बहुबद्धमपि भासमानं नरदेवाभिमानं रजसा तमसानुविद्धेन मदेन तिरस्कृताशेष भगवत्प्रियनिकेतं पण्डितमानिनं सा भगवान् ब्राह्मणो ब्रह्मभूत सर्वभूत सुहृदात्मा योगेश्वरचर्यायां नातिव्युत्पन्नमतिं स्मयमान इव विगतस्मय इदमाह। ब्राह्मण उवाच त्वयोदितं व्यक्तं विप्रलब्धं भर्तुः स मे स्यादद्यदि वीरभारः गन्तुर्यदि स्यादधिगम्य मध्वा पीवेति रासौ न विदां प्रवादः। स्थौल्यं कार्श्यं व्याधय आधयश्च क्षुत्रङ्गभयं किलिरिच्छा जरा च निद्रा रतिर्मन्युरहं मदः शुचो देहेन जातस्य हि मे न सन्ति। जीवन्मृतत्वं नियमेन राजनाद्यन्तवद्यद्विकृतस्य दृष्टं स्वस्वाम्यभावो ध्रुव ईडय यत्र तर्ह्युच्यतेऽसौ विधिकृत्य योगः। विशेषबुद्धेर्विवरं मनाक्ष पश्याम यन्व्यवहारोऽतन्यत् क ईश्वरस्तत्र किमीशितव्यं तथापि राजन् कर्वाम। किं ते उन्मत्तमत्त जडवत् स्वसंस्थां गतस्य मे वीर चिकित्सितेन अर्थः कियान् भवता शिक्षितेन स्तब्धप्रमत्तस्य च पिष्टपेशः। श्री शुक उवाच एतावदनुवादपरिभाषया प्रत्युदीर्य मुनिवर उपशमशील उपरता नात्म्यनिमित्त उपभोगेन कर्मारब्धं व्यपनयन्राजयानमपि तथोवाह।
स चापि पाण्डवेय सिन्धुशौवीरपतिस्तत्त्वजिज्ञासायां सम्यक् श्रद्धयाधिकृताधिकारस्तद्धृदये ग्रन्थिमोचनं द्विजवच आश्रित्य बहुयोग ग्रन्थसम्मतं त्वरयावरुह्य शिरसा पादमूलम् उपसृतः क्षमापयन् विगतनृपदेवस्मै उवाच कस्त्वं निगूढश्चरसि द्विजानां बिभर्षि सूत्रं कथमोऽवधूतः कस्यासि कुत्रत्य इहापि कस्मात् क्षेमाय नश्चेदशिनोत शुक्लः नाहं विशङ्के सुरराजवज्रान् न त्रयक्षशूलान् न यमस्य दण्डात् न अग्न्यर्कसोमानिलवित्तपाष्ट्राच्छङ्के भृशं ब्रह्मकुलावमानात् नाहं विशङ्के सुरराजवज्रान् न त्रयक्षशूलान् न यमस्य दण्डात् न अग्न्यर्कसोमानिलवित्तपाष्ट्राच्छङ्के भृशं ब्रह्मकुलावमानात् ब्राह्मण तद्ब्रूह्य संगो जड़ विज्ञानविदो विचरस्य पारः वचांसि योगग्रथितानि साधो नः क्षमन्ते मनसापि भेत्तुम् अहं च योगेश्वरम् आत्मतत्त्वविदां मुनीनां परमं गुरुं वै प्रष्टुं प्रवृत्तः किमिहारणं तत् साक्षाद्धरिं ज्ञानकलावतीर्णं सा वै भवालोकनिरीक्षणार्थम् अव्यक्तलिङ्गो विचरत्यपि श्वित योगेश्वराणां गतिमन्दबुद्धिः कथं विचक्षितगनुबन्धः दृष्टः श्रमः कर्मत आत्मनो वै भर्तुर्गन्तुर्भवश्चानुमन्ये यथा सतोदानयनाद्यभावात् समूल इष्टो व्यवहारमार्गः स्थाल्यग्नितापात् पयसोभितापस्तत्तापतस्तण्डुलगर्भरन्ध्रिः देहेन्द्रियाश्वासयसन्निकर्षात् तत्संसृतिः पुरुषस्यानुरोधात् शास्त्राभिगोप्ता नृपतिः प्रजानां यः किङ्करो वै नपि नष्टिपेष्टं स्वधर्ममाराधन्मच्युतस्य यदिह मानो विजहात्यघौघं तन्मे भवान्नरदेवाभिमानमदेन तुच्छीकृतसत्तमस्य कृषिष्टमैत्रीदृशमार्तबन्धो यथा तरे सद्बध्या नमः न विक्रिया विश्वसुहृत्सखस्य सामेन वीताभिमतेस्तवापि महद्भिमानात् स्वकृताद्धिं मातृङ्गनक्षत्य दूरादपि शूलपाणिः इति महापुराणे पारमहंस्यां संहितायां गोविन्दं तुभ्यमेव समर्पयेत्।